उषदेव मातरः दुष्मारङ्गमामवः यक्षयाय जन्मथा पूजनयथाचनः क्षीरं समर्पयामि अथ शुद्धोदकस्नानं समर्पयामि गोक्षीरं समर्पयामि क्षीराभिषेचनानन्तरं शुद्धोदकस्नानं समर्पयामि పట్టుకో సార్ పట్టుకో పెరుగు దాంట్లో వేసుకోవడం సార్ పెరుగు వేసి పెట్టుకో పెరుగు అది దాంట్లో బాక్స్ లోడ్ ఉంది అది పాలు పెరుగు వేరే ఇష్టం పాలు లాస్ట్ లేదా పెరిగేదా ओम दधिग्रावरुणाकारकं कृष्णारस्वस्य वाजिनः सुरभिनोमकाकत्रणखमायोगं शितारिषतु दद्नास्नापयामि वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रबधनाय नमः सर्वभूतदमनाय नमः मनोन्मनाय नमः ओम यावस्यवतमोर्गतस्य भाजितरः उषधीरिममादरः तस्मारङ्गमामवः सक्षयाय जन्मथा आपूजनयथाचनः ओम शुक्रमासिज्योतिरसु तेजसे देवावसविदात्मनादक्षेत्रेण पवित्रेण पसा सूर्यस्य रश्मिभिः आज्येना स्नापयामि अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्रारूपेभ्यः यावस्यवतमोर्गतस्य भाजितरः उषधीरिवमादरः तस्मारङ्गमामवः यस्य क्षयाय जन्मथा पूजनयथाचनः हनी बाटल కేజీ బాటిల్ తెచ్చింది కదా సార్ ఇవి నిన్న యోగా ఇచ్చినారు 1+1 ఆఫర్ ఉంటుంది అవును అది 1+1 ఆఫర్ అది ओम मधुराचारदाय देवदक्षरन्तु सिन्धवः माध्वीरन सन्तोषधेः मधुरक्त मधोदधिपति पार्थिवगं प्रजः मधोज्जौरस्तपिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नापयामि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मधुना स्नापयामि